ॐ श्री अष्टोत्तर शतनामावली ॐ श्री सायिनादाय नमः ॐ लक्ष्मीनारायणाय नमः ॐ कृष्णरामशिवमारुत्यादिरूपाय नमः ॐ शेषसायिने नमः ॐ ं गोदावरीतटशिरिडिवासिने नमः ॐ भक्तहृदयालयाय नमः वों सर्वहृन्निलयाय नमः वों भूतावासाय नमः वों भूतभविष्यद्भाववर्जिताय नमः ॐ कालातीताय नमः ॐ कालाय नमः ॐ कालकालाय नमः ॐ कालदर्पदमनाय नमः ॐ मृत्युञ्जयाय नमः ॐ अमत्याय नमः ॐ मत्स्याभयप्रदाय नमः ॐ जीवाधाराय नमः ॐ सर्वाधाराय नमः वों भक्तावनसमर्दाय नमः वं भक्ताननप्रतिज्ञाय नमः ॐ अन्नवस्त्रदाय नमः ॐ आरोग्यक्षेमदाय नमः ॐ धनमाङ्गल्यप्रदाय नमः ॐ बुद्धिसिद्धिप्रदाय नमः ॐ पुत्रमित्रकलत्रबन्धुदाय नमः ॐ योगक्षेमवहाय नमः ॐ आपद्बान्धवाय नमः ॐ मार्गबन्धवे नमः ॐ भुक्तिमुक्तिस्वर्गापवर्गदाय नमः ॐ प्रियाय नमः ॐ प्रीतिवर्धनाय नमः अन्तर्यामिने नमः वों सच्चिदात्मने नमः ॐ नित्यानन्दाय नमः ॐ परमसुखदाय नमः ॐ परमेश्वराय नमः ॐ परब्रह्मणे नमः ॐ परमात्मने नमः वों ज्ञानस्वरूपिणे नमः ं जगतः पित्रे नमः ॐ भक्तानां मातृदातृपितामहाय नमः वों भक्ताभयप्रदाय नमः वं भक्तपरदादीनाय नमः वं भक्तानुग्रहकराय नमः वों शरणागतवत्सलाय नमः ं भक्तिशक्तिप्रदाय नमः वों ज्ञानवैराग्यप्रदाय नमः वों प्रेमप्रदाय नमः वों संशयप्रहृदयदौर्बल्य पापकर्मवासनाक्षयकराय नमः वों हृदयग्रन्थिभेदकाय नमः वों कर्मध्वंसिने नमः ॐ शुद्धसत्त्वस्थिताय नमः ॐ गुणातीतगुणात्मने नमः ॐ अनन्तकल्याणगुणायने नमः ॐ अमितपराक्रमाय नमः ॐ जैने नमः ॐ दुर्दर्शाक्षोभ्याय नमः ॐ अपराजिताय नमः ॐ त्रिलोकेषु अविगातगतये नमः वं अशक्त्यरहिताय नमः ॐ सर्वशक्तिमूर्तये नमः ॐ सुरूपसुन्दराय नमः ॐ सुलोचनाय नमः ॐ बहुरूपविश्वमूर्तये नमः ॐ अरूपाव्यक्ताय नमः ॐ अचिञ्च्याय नमः ॐ सूक्ष्माय नमः ॐ सर्वान्तर्यामिने नमः ॐ मनोवागतीताय नमः ॐ प्रेमूर्तये नमः ॐ सुलभदुर्लभाय नमः ॐ असहायसहायाय नमः ॐ नादनादीनबान्धवे नमः ॐ सर्वभारभृते नमः ॐ अकर्मानेककर्मनुकर्मिणे नमः ॐ पुण्यश्रवणकीर्तनाय नमः ॐ तीर्थाय नमः ॐ वासुदेवाय नमः ॐ सतङ्गतये नमः ॐ सत्परायणाय नमः ॐ लोकनादाय नमः ॐ पावनानगाय नमः ॐ अमृतांशवे नमः ॐ भास्करप्रभाय नमः ॐ ब्रह्मचर्य तपश्चर्यादिसुव्रताय नमः ॐ सच्चधर्मपरायणाय नमः ॐ सिद्धेश्वराय नमः ॐ सिद्धसङ्कल्पाय नमः ॐ योगेश्वराय नमः ॐ भगवते नमः ॐ भक्तवत्सलाय नमः ॐ सत्पुरुषाय नमः ॐ पुरुषोत्तमाय नमः ॐ सच्चतत्त्वबोधकाय नमः ॐ कामादिषड्वैरिध्वंसिने नमः ॐ अभेदानन्दानुभवप्रदाय नमः ॐ समसर्वमतसम्मताय नमः ॐ श्रीवेङ्कटेश्वरमणाय नमः ॐ श्री दक्षिणामूर्तये नमः ॐ अद्भुतानन्दचर्याय नमः ॐ ॐ प्रपन्नातिहराय नमः ॐ संसार सर्वदुःखक्षयकराय नमः वुं सर्वविस्सर्वतोमुखाय नमः ॐ सर्वान्तर्बहिस्थिताय नमः ॐ सर्वमङ्गलकराय नमः ॐ सर्वाभीष्टप्रदाय नमः ॐ समरससन्मार्गस्थापनाय नमः समर्दसद्गुरुश्री सायिनादाय नमः